विश्वस्य यस्थितिलयोद्भव हेतुराद्यः योगेश्वरैरपि दुरत्यज योगमार्गः क्षेमं विधास्यति स नो भगवांस्त्रधीशः त्रातास्मदीय विमृशेन कियानिहार्थः। भागवते चतुर्मुखः ब्रह्मा सर्वान् देवान् एवं समाश्रयास इति श्रूयते। अयं जगदादिजः परमात्मा इदं विश्वम् उद्भावयते, स्थापयते, प्रलाययति च। योऽयं योगमार्गः ज्ञानमार्गः भक्तान् परमात्मानं प्रापयते, अयं योगमार्गः योगेश्वरैः ब्रह्मादिभिः अपि साकल्येन प्रत्येतुं न शक्यते। अयं भगवान् त्रिधीशः, लोकत्रयस्य ये पालकाः देवाः तेषामपि अधिपतिः। अयमेव भगवान् नः सर्वेषां क्षेमम् अप्राप्तस्य दानं प्राप्तस्य रक्षणं च विदाधास्यते। सः अस्य समस्तस्य प्रपञ्चस्यापि त्राता। अस्माकं सर्वेषां देवर्षि पितृचक्रवर्ते नराणां विमृशेन किं प्रयोजनं लभ्यते? संसारे ताटप्यमानाः वयमपि कथम् अस्माकं जीवनं घटते, कश्च जीवनोपायः, कथं वयम् एतानि कष्टानि परिहर्तुं शक्नुमः, कथं च सुखं लभेमहि इति केचन पामराः चिन्तामग्नाः दृश्यन्ते। अपरे तु केचन कथं भगवद्विषयकानि शास्त्राणि शृणवाम, कथं च श्रुतान् शास्त्रार्थान् मन्महे, कथं च भगवन्तं कल्याणरूपं धीमहि इति चिन्तया नूनं पीड्यन्ते। सर्वस्मिन्नपि काले देहे च अयं भगवानेव मूलरूपेण स्थित्वा अथवा भुवि अवतीर्य वा सर्वेषां भक्तानां कष्टानि परिहार्षीत् इति इतिहास पुराणादिषु श्रूयते। स एव वराह नरसिंहरूपाभ्यां रामकृष्णरूपाभ्यां च इमां भूमिम् अलङ्कुर्वाणः तान् दैत्यान् विनाशयामास। अपि च यदा यदा धर्मस्य ग्लानिः भवति अधर्मस्य अभ्युत्थानं भवति तदा अयमेव कपिल दत्तात्रेय व्यासादिरूपेण अवतीर्य सर्वान्
शास्त्रप्रकारान् उज्जहार स्वीयेभ्यः भक्तेभ्यः तेषां च अर्थान् उपदिदेश। सर्वेषामस्माकं वैयक्तिके जीवने अनुभूयमानानि कष्टानि एवं अस्य समस्तस्य विश्वस्य कष्टान्यपि अयमेव भयकृद्भयनाशनः परमात्मा परिजहार। अयमेव भगवान् साधून् तत्र त्रायते त्रास्यते च। अयमेव खलु दुष्टान् विनाशयामास, विनाशयति अद्य, विनाशयिष्यति च। धर्मं च संस्थापयिष्यति। अतः कुतः वयं सर्वे कष्टपरिहारोपायं सुखप्राप्त्युपायं च विमृशाम। सर्वमपि भारं भारभृति भगवती निधाय तमेव अनन्यचेतसा शरणं गच्छाम। स एव च स्वस्य भक्तान् वृणोति, तान् भक्तान् शास्त्राणि श्रावयिष्यति, श्रुतान् शास्त्रार्थान् युक्तिभिः मानयिष्यति। अपि च स्वस्य भगवतः कल्याणरूपं चित्ते ध्यापयति। शास्त्रैः प्राप्तं परोक्षज्ञानं दृढीकरोति, मानसापरोक्षं च ददाति, अन्ततः स्वरूपापरोक्षं दत्त्वा मुक्तिं मौक्तसुखं च ध्रुवं दास्यते। इत्येवं जीवाभिमानी कालाभिमानी च ब्रह्मा सर्वान् देवादिकान् साधकान् समादधे।